शिवाष्टोत्तरशतनामपूजा ॐ नमः शिवाय ॐ महेश्वराय नमः ॐ शम्भवे नमः ॐ पिनाकिने नमः ॐ शशिशेखराय नमः ॐ वामदेवाय नमः ॐ विरूपाक्षाय नमः कपवर्धिने नमः ॐ नीललोपिताय नमः ॐ शङ्कराय नमः ॐ शूलपानवे नमः ॐ काट्वाङ्गिने नमः ॐ विष्णुवल्लभाय नमः ॐ शशिविष्टाय नमः ॐ अम्बिकानादाय नमः ॐ श्रीकण्ठाय नमः ॐ भक्तवत्सलाय नमः ॐ भावाय नमः ॐ शर्वाय नमः ॐ त्रिलोकेशाय नमः ॐ शितिकण्ठाय नमः ॐ शिवप्रियाय नमः ॐ उग्राय नमः ॐ कपालिने नमः ॐ कामराय नमः ॐ अन्धकासुरवन्दनाय नमः ॐ अन्धकासुरसुदनाय नमः ॐ गङ्गाधराय नमः ॐ ललाटाक्षाय नमः ॐ कालकालाय नमः ॐ कृपनिधये नमः ॐ भीमाय नमः ॐ परुषहस्ताय नमः ॐ मृगपानये नमः ॐ जटाधराय नमः ॐ कैलासवासिने नमः कवचिने नमः ॐ कटोराय नमः ॐ त्रिपुरान्तकाय नमः ॐ वृषङ्काय नमः ॐ वृषभारुडाय नमः ॐ भस्मोद्दिलितविग्रहाय नमः ॐ सामप्रियाय नमः ॐ सर्वमायाय नमः त्रयामूर्तये नमः ॐ अनीश्वराय नमः ॐ सर्वज्ञाय नमः ॐ परमात्मवे नमः ॐ सोमसूर्याग्निलोचनाय नमः ॐ अविषे नमः ॐ यज्ञमायाय नमः ॐ सोमाय नमः ॐ पञ्चव्रक्ताय नमः ॐ सदाशिवाय नमः ॐ विश्वेश्वराय नमः ॐ वीरभद्राय नमः ॐ गणनादाय नमः ॐ प्रजापतये नमः ॐ हिरण्यपतये नमः ॐ दुर्दाशाय नमः ॐ गिरीशाय नमः ॐ गिरीशाय नमः ॐ अनगाय नमः ॐ भुजङ्गभूषणाय नमः ॐ भार्गाय नमः ॐ गिरिद्वन्विन्ये नमः ॐ गिरिप्रियाय नमः तिवासये नमः ॐ पुरारतये नमः ॐ भगवते नमः ॐ प्रमादीपाय नमः ॐ मृत्युञ्जयाय नमः ॐ सूक्ष्मतनवे नमः ॐ जगद्विवासिने नमः ॐ जगद्गुरवे नमः ॐ व्योमकेशाय नमः ॐ महासेनजनकाय नमः ॐ चारुविक्रमाय नमः ॐ रुद्राय नमः ॐ भूतपतये नमः ॐ स्थानवे नमः ॐ महिर्बुद्ध्याय नमः ॐ दिगम्बराय नमः ॐ अनेकात्मने नमः नो अष्टमूर्तये नमः ॐ सात्विकाय नमः ॐ शुद्धविग्रहाय नमः ॐ शाश्वताय नमः ॐ कण्डवरशवे नमः ॐ अजाय नमः ॐ पाशविमोचनाय नमः ॐ मृडाय नमः ॐ पशुपतये नमः ॐ देवाय नमः ॐ महादेवाय नमः ॐ अव्याय नमः ॐ हरये नमः ॐ पुषादन्ते विदाय नमः ॐ अव्यग्रायाय नमः ॐ दक्षद्वराय नमः ॐ हरये नमः ॐ भगवत्नेत्राविदे नमः ॐ अवख्याय नमः ॐ सहस्रकाय नमः सहस्रवदने नमः ॐ अपवर्गप्रदाय नमः ॐ अनन्ताय नमः ॐ परमेश्वराय नमः ॐ शि अष्टोत्तरशतनामवलिपूजान् समर्पयामि नमः शिवाय ॐ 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 नमः शिवाय नमः शिवाय ॐ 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 शिवाय नम शि शिय नमः शिवाय नमः शिवाय नमः शिवाय नमः शिवाय नमः शिवाय शिवाष्टोत्रशतना पूजा ओम नमः शिवाय नमः शिवाय शंभो शंकरा महादेव